अथ श्रीविष्णुसहस्रनामस्तोत्रम् ॐ श्रीगणेशाय नमः ॐ श्री परमात्मने नमः यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे विष्णवे वैशम्पायन् उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत उवाच किमेकं दैवतं लोके किमुवाप्तेकं परायणं सुवन्तं कं कर्मचन्तः प्राप्नुयुर्मानवः शुभं को धर्माः सर्वधर्माणां भवताः परमो मताः किं जपन मुच्यते जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात् भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमम सहस्रेण पुरुषाः सततोत्थितः मेव चा नित्यं भक्त्या पुरुषं व्ययं द्यायं स्तुवन्नमस्यश्च यजमानस्तमेव च अनाधिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतो भवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवेरचेन्नरः सदा परमं यो महत्तेजाः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रां यो मङ्गलानां च मङ्गलं देवतं देवतानां च भूतानां यो व्ययः पिता यताः सर्वाणि भूतानि भवन्त्यादि युगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ॐ विश्वं विष्णुर्वषत्कारो भूतभव्य भवत्प्रभुः भूतकृत् भूतभृत् पावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमां गतिः अव्ययाः पुरुषाः साक्षी क्षेत्रों च योगो योग प्रदाना नेता प्रधान पुषेरा नरसिंह वपु श्रीमा केशवाषोत्तम सर्वा शर्वा शिवा स्थानुर्भूता दिर्निरव्य संभव भावनो भर्ता प्रभवा प्रभुरेरा स्वयंभूः शंभुरादि पुष्कराक्षो महास्वन अनादनो धाता धातुरुत्तमः अमेयो ऋषिकेश अमर प्रभु विश्वकर्मा मनुस्त स्तविष्टा स्तवीरो ध्रुवा हा। अग्राह्या हा हा लोहिताक्ष प्रतर्दन प्रभूतस्त्री क्धाम पवित्र मंगल पर ईशानाण प्राणो ज्येष्ठा श्रेष्ठा प्रजापति हिण्यगर्भो भूगर्भो माधव मधुसूदन ईश्वरों विक्रमी धन्वी मेधावी विक्रम क्रमा अनुत्तमो दुरादर्शा कृतज्ञतिराम्वान्ण शर्म विश्वरेता प्रजाभवा संवत संवत्सरो व्या प्रत्यय सर्वदर्शन अजा सर्वेरा सिद्धा सिद्धि सर्वा दिच्युता वृषाकियायात्माग विसुवसुमना सत्या सामत्मा संता समोघ का पुंदरी काो वृषकर्मा वृषाकृति रुद्रो बहु शिरा बप्लुर्श्वोनि शुचिश्रवा अमृता शाश्वतस्तानुवारोहो वेदो वेद वेद विद्यंगो वेद वेद विदि लोकाध्यक्षाध्यक्ष धर्माध्यक्षाकता क्रुता चतुरात्मा चतुर्व्यूव चतुर्दश्रच्चतुर्भुज भ्राजिष्णुर्भोजन भोक्ता सहिष्णुर्जगदतिजा अनघो विजयोजेता विश्वनि पुनर्वसु उपेन्द्रो वामशुरमोखा शुचिर्चिता अतीन्द्र संग्रह सर्गो ध्रुतायमो यम वैद्यो वैद्या सदागी विरहा मधु अतीन्द्रियो महामायो महोत्साह महाबला महाबुद्धिर्मी महाशक्तिर्मुति महा महा अनिर्देश्य वु श्रीमात्मा महतृतृक महेश्वासो महीभर्ता श्रीनिवास सता अद्धा सुरानंदो गोविंदो गोविंदंपति वरीचिर्दमनो हंसा सुपर्णो भुजगोत्तम हिण्यनाभा सूतप पद्मनाभ प्रजापति अमृत्यु सर्वद सिंह संधाता संधिमान स्थिरा अजो दुर्मण शास्ता विश्रुतात्मा सुरारिहा ताम सत्या सत्यपराक्रमा निमिषो निमिषा निमशो वाचस्पति रुदारति वाचस्पतिदारति श्रीमान न्यायो नेता समीरणः सहस्रमूर्ध विश्वात्मा सहस्राक्ष सहस्रपात आवर्तनोंवृत्तात्मा संवृता संप्रमर्तना आहासनवर्तको धरणीतराः सुप्रसादः प्रसन्नात्मा विश्वतृक् विश्वभुग् विभु सत्कर्ता सत्कृता साधुर्जन्नोर्नायण नर असंख्य प्रमेत्मा विशिष्टा शिष्टकृच्युचि सिद्धार्थ सिद्धि सिधना वृषा हि वृषभ विष्णुवृषपर्वा वृषोदरा वर्धनो वर्धम विविक्ता श्रुति सागर सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसु नईकूपो बृहृत शिपिविष्टा प्रकाशन ओजस्तेजो द्युतिधर प्रकाशात् प्रतापन रुद्धा हास्पष्टाक्षरोमंत्रष्ट चंद्रान्शुर्पाशकर्तिति ही अमृतान्शुद्धवोभानु हो शशबिंदु हो सूर्येश्वरा हा आवशदम जगता हा सेतु सत्यधर्म पराक्रमा हा भूत बाव्य बावन्ना पवना हा पावनो नला हा कामा हा कामकृतकंता कामा हा कामप्रदा हा प्रभु हो युगादी कृत्युगावर्तो नैकमायो महाशना हा अत्रु इष्टो विशिष्ठा हा शिष्टेश्था शिखण्डी नहु शोभुषा हा क्रोधा क्रोध कृतकर्ता विश्वबाहुर महीधरा हा अच्युता मही हा, हा प्रतिथा हा प्राना हा प्रानदो वासवानुजा हा अपाम निदिर वरदो वायुवाहना हा वासुदेवो ब्रह्मपानुर आदि देव शुरा हा अनुकूलाः शतावर्ता पद्मीपद्मनि भेक्षणः पद्मनाभो रविन्दाक्षा पद्मगर्भा शरीरभृत महत्तिर्वृत्थो वृद्धात्मा महाक्षो गरुडत्वजाः अतुलाः शरभो भीमा समयत्नो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः रोहितो मार्गो हेतुर्दामो दरस्सहा महीधरो महाभागो वेगवानमिताशनः उद्भवाः क्षोभणो देवा श्रीगर्भा परमेश्वरः करणं कारणं कर्ता विकर्तागहनो गुहा वेवसायो व्यवस्थानः संस्थानास्थानदो ध्रुवः परद्धिर्हि परमस्पष्टस्तुष्टा पुष्टा सुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो विरहा विरहाशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषाः प्राणाः प्राणदः प्रणवाः पृथुः हिरण्यगर्भा शत्रुघ्नो व्याप्तो वायो रदोक्षजः ऋतुः सुदर्शनः कालाः परमेष्टि परिग्रहा उग्रासंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारास्थावरस्थाणु प्रमाणं विजमव्ययम अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णा स्थविष्टो भूर्धर्मयूपो महामखः नक्षत्रर्नेमिर्नक्षत्रे क्षमाः क्षामाः समीहनाः यज्ञ इजो महेज्ञश्च क्रतुं सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञान अनुत्तमम् सुव्रताः सुमुखाः सूक्ष्माः सुघोषाः सुखदाः सुहृत मनोहरो जीतक्रोधो वीरबाहुर्विदारणः स्वापनाः स्ववशो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सि रन गर्भोधने धर्म गुग्धर्म कृद्धर्मी सतसतक्षरम अक्षरम अविज्ञाता सहस्रांशुर्धाता गभस्तीमी सत्वस्ता सिंहो भूत महेश आदिदेव महादेव देंेशो दृत्कु देव उत्तरो गो गोपतिगोता ज्ञानगम्यातन शरीरभूतभृतभो कपीन्द्रो भूरी दक्षिण सोमपोमृतपासोमा पुरुजित्पुरुसप्तमः विनयो जया सत्यसन्धो तासार्हासात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मुकुन्दोऽमितविक्रमः अम्भोनिधिरन्तात्मा महोदधिशयोऽन्तकः अजोमहार्हा स्वाभाव्यो जीतामित्रा प्रमोदनः आनन्दो नन्दनो नन्दा सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्या कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाश्रृङ्गा कृतान्तकृत महाबराहो गोविन्दा सुषेणा कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्र गदाधराः वेदाः स्वाङ्गुजिताः कृष्णो दृढाः अच्युतः वरुणो वारुणो वृक्षाः पुष्कराक्षो महामलः भगवान् भवगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गति सप्तमः सुधन्वा खण्डपरशुरदारुणो द्रविणप्रदा दिवि स्पृक्सर्वतृक्व्यासो वाचस्पतिरयो निजः त्रिसामा सामगः साम निर्वाणम् मेषजम्बिशक संन्यासकृच्छमा शान्तो निष्ठां शान्तिः परायणम् शुभाङ्गा शान्तिदः स्रष्टा कुमुदाः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषवाक्षो वृषप्रियः अनीवर्ती निवृत्तात्मा संक्षिप्ता क्षेमकृचिव श्रीवासा श्रीपति श्रीमतां श्रीनिवासा श्रीनिधि श्रीविवन श्रीधरा श्रीक्रेया श्रीमाकत्रयाक्ष स्वक्षा स्वंगा शतानंदो नंदीर्ज्योतिर्गणेशर विजेतात्मा विधेयात्मा सत्कर्ति संशय उदीर्ण सर्वतक्षूर शाश्वत स्थिरा भूषयो भूषणो भूतिर्शोकाशोकनाशन अर्चिष्मार्चिता कुंभो विशुद्धात्मा विशोधना अनिधो प्रतिरता प्रत्युम अमितक्रमा काल नेमी त्रिलोकात्मा त्रिलो शौरीवशूर केशवा केशिहा हरि कामदेव काम कामी कांता कामीकांतागम अनिर्देश्य अनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृदब्रह्मा ब्रह्मब्रह्मविवर्धनः ब्रह्माविदब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजामहोरगः महाक्रतुर्महायज्वा महायज्ञो महाहवि स्तव्याः स्तव्यप्रियाः स्तोत्रं स्तुतिः स्तोतारणप्रियाः पूर्णाः पुरैता पुण्या पुण्यकीर्तिरनामयः मनो च वसुरेता वसुप्रदः वसुप्रदो वासुदेवो हविः सत्कतिः सत्कृतिः सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठा सन्निवासा सुयामुनः भूता वासो वासुदेवः निलयो नलाः दर्पहा दर्पदो दृप्तो दुर्तरोथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिर्व्यक्ताः शतमूर्तिः शताननः एको नैकाः सवाक्कः किं यतत्पदम अनुत्तमम लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गचन्दनागदि विरहाविषमाः शून्यो घृताशीरचलश्चलाः अमादिमानदो मान्यो लोकस्वामी त्रिलोकद्रुक सुमेधामेधजोधन्या सत्यमेधा धराधराः तेजो भृशो दुतीधरा सर्वशस्त्र भृतांबरा प्रग्रहो निग्रहो व्यक्रो नईक श्रृंगो गाग्रज चतुर्बाश चतुर्व्यूमश्चतुति चतुर चुरात्मा चतुर्भव चतुर्वेद विदात सौ निवृत्ता दुर्जयो दुरतीक्रमा दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोकसारंगतंतुस्तुवर्धन इंद्रकर्मा महाकर्मा कृतकर्मा क्रुत कृतागमः उद्भवा सुन्दरः सुन्दो रत्ननाभासुलोचना अर्को वाचसनाश्रृङ्गि जयन्तस्सर्विन्दुरक्षवागीश्वरेश्वरः महारुदो महागर्तो महाभूतो महानिधिः कुमुदाः कुन्दराः कुन्दा पर्जन्या पावनो नीलः अमृताशोऽमृतवपुः अम्रुत सर्वज्ञा सर्वतोमुखः सुलभाः सुव्रताः सिद्धा शत्रुजिश्शत्रुतापना अश्वत्थ ओदुंबरो अश्वत्थचाणुरांध्र निषूदन सहस्राचि सामचिवा सप्तहा सप्तवाहना अमूर्ति अनघोचित भयकृत भयनाशन अनुर्बृत्शा स्थूलो गुणभृनिर्गुण महान अधृता स्वध्रुता स्वास्थ्यंशो वंशवर्धन भारभृतकथितो योगी योगीशा सर्वकामदः आश्रमाः श्रवणाः क्षामाः सुपर्णो वायुवाहनाः धनुर्धरो धनुर्वेदो दण्डोदम ईता दमाः अपराजिता सर्वसहो नियन्ता नियमो यमः सत्त्ववान सात्विकः सत्याः सत्यधर्मपरायणः अभिप्राया प्रियार्होर्हा प्रियकृत्प्रीतिवर्धनः विहाय स गतिर्ज्योतिर् सुरुचिर्हुत रविर्विरोचनः सूर्या सविता रविलोचनः अनन्तो हूत भुगभोक्ता सुखदो नैकजोग्रजाः अनिर्विण्णः सदा मर्षि लोकाअदिष्टान् अद्भुतः सनातसनातनतमाः कपिलाः कपिरप्ययः स्वस्तितः स्वस्ति कृत्स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौत्राकुण्डलीचक्री विक्रम्युर्जितशासनः शप्ततिगशप्तसः शिशिराः शर्वरीकराः अक्रूराः पेशलो दक्षो दक्षिणः क्षमिणां वरः विद्वत्तमो वीतभया पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः विरहारक्षणाः सन्तो जीवनपर्यवस्थितः अनन्तरूपोऽन्तश्रीर्जितमन्युर्भयापहा चतुरस्त्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुर्भुवो लक्ष्मीः सुविरो रुचिराङ्गदः जननो जनजन्मादिर् जन भीमो ओ भीम पराक्रमह आधार निलयोधाता पुष्पहासा प्रजागरा ऊर्त्वगाहा सत्पथाचारा प्राणदा प्रणवहा पणहा प्रमाणं प्राण निलयाहा प्राणवृत् प्राणजीवनह तत्त्वं तत्वविदेकात्मा जन्ममृत्यु जरा तिगहा भूरभुवाहा सविता प्रपिका महा यज्ञो यज्ञपति यत्नय रचवा यज्ञांगो यज्ञवाहनह यज्ञवृत्त यज्ञकृत्यत्नी यज्ञभुकियज्ञसाधनाः यज्ञान्तकृत्यज्ञगुह्यमन्नामन्नाद एव च आत्मयोनि स्वयं जातो वैखानासामगायनः देवकीनन्दनः स्त्रष्टा क्षितिशः पापनाशनः शङ्खपृन्नन्दकी चक्री शाङ्करधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्या सर्वप्रहरणायुधः सर्वप्रहरणायुधः ॐ नम इति अवधूतचिन्तन श्रीगुरुदेवदत्त इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रदिव्यानां शेषेण प्रकीर्तितं य इदं शृणुयन् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयत् किञ्चित् सोमुत्रेह च मानवः वेदान्तगो ब्राह्मणः स्यत्क्षत्रियो विजयी भवेत् वैश्योधनसंवृत्तः स्याच्चुद्राः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयुद्धर्म अर्थार्थी अर्थप्राप्नुयात् कामान् प्राप्नुयात् कामे प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान्या सदुत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्ना मेत् प्रकीर्तयेत् यशः प्राप्नोति विपुलम् ज्ञाति प्राधान्यमेव च अचलं श्रेयमवाप्नोति श्रेयाः प्राप्नो, प्राप्नो अनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्रोगो द्युतिमान् बलरूपगुणान्वितः रोगार्तो रोगार्थोमुच्यते रोगात् बद्धो बद्धोमुच्चेत् बन्धनात् भयान्मुच्यते भीतस्तु मुच्चेतापन्नापदः दुर्गाण्यतीरत्याशु पुरुषाः पुरुषोत्तमम् स्तुवन्नामसहस्रेण नित्यं भक्तिसमन्विता वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुतात्मा याति ब्रह्म सनातनं न शुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधिभयं नैवोपजायते इमं स्तवमधियानः श्रद्धा भक्तिसमन्विताः युच्चेतात्मकसुःखशान्ति श्रीद्रुतिस्मृतिकीर्तिभा न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्याना भक्तानां पुरुषोत्तमे द्यौ स चन्द्रार्कनक्षत्रा खं दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं स यक्षोरगराक्षसं जगत्वशे वर्ततेदं कृष्णास्य स चराचरम् इन्द्रियाणि मनोबुद्धि सत्वं तेजोबलं बलं धृतिः वासुदेवात्मकान्याहो क्षेत्रं क्षेत्रज्ञ एव च सर्वगमानामाचारः प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयाः पितरो देवा महाभूतानि धातवः जङ्गमा जङ्गमं वेदं जगत् नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं विद्याः शिल्पादिकर्म च वेदाशास्त्राणि सर्वं जनार्दनात् एको विष्णुर्महत्भूतं पृथगभूतान्यनेकषः त्रिल्लोकान् व्याप्य भूतात्मा भुक्ते विश्वभुगव्ययाः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठित्य इच्छेत पुरुषाः श्रेयाः प्राप्तुं सुखानि च विश्वरमजम जगताहा प्रभवाप्ययम् भजंती ये पुष्कक्षमे पराभव ओं तत्सदी श्री महाभारते शत साहसायाँ संहिताया वैयासीक्यामुशासके भीष्मुधिष्ठिर संवाद श्री विष्णु दिव्यसहस्रनामस्त्र हरि ओं तत्स हरि ओं तत्स हरि ओं तत्स नमो भगवते वासुदेवाय गुरुदेव दत्त